अथ चत्वारिंशः सर्गः। मारीचस्य तु तद्वाक्यम् क्षमम् युक्तम् च रावणः उक्तो न प्रतिजग्राहमर्तुकाम इवौषधम्। तम् पथ्यहितवक्तारम् मारीचम् राक्षसाधिपः अब्रवीत्परुषम् वाक्यमयुक्तम् कालचोदितः। दुष्कुलैतदयुक्तार्थम् मारीचमयि कथ्यते वाक्यम् निष्फलमत्यर्थम् बीजमुक्तमिवोशरे। त्वद्वाक्यैर्न तु माम् शक्यम् भेत्तुम् रामस्य संयुगे मूर्खस्य पापशीलस्य मानुषस्य विशेषतः। यस्त्यक्त्वा सुहृदो राज्यम् मातरम् पितरम् तथा स्त्रीवाक्यम् प्राकृतम् श्रुत्वा वनमेकपदे गतः। अवश्यम् तु मया तस्य संयुगे खरघातिनः प्राणैः प्रियतरा सीता हर्तव्या तव सन्निधौ। एवम् मे निश्चिता बुद्धिर्हृदि मारीच विद्यते न व्यावर्तयितुम् शक्या सेन्द्रैरपि सुरासुरैः। दोषम् गुणम् वा सम्पृष्टस्त्वमेवम् वक्तुमर्हसि अपायम् वा उपायम् वा कार्यस्यास्य विनिश्चये। सम्पृष्टेन तु वक्तव्यम् सचिवेन विपश्चिता उद्यताञ्जलिना राज्ञो य इच्छेद्भूतिमात्मनः। वाक्यमप्रतिकूलम् तु मृदुपूर्वम् शुभम् हितम् उपचारेण वक्तव्यो युक्तम् च वसुधाधिपः। सावमर्दम् तु यद्वाक्यमथवा हितमुच्यते नाभिनन्देत तद्राजा मानार्थी मानवर्जितम्। पञ्चरूपाणि राजानो धारयन्त्यमितौजसः अग्नेरिन्द्रस्य सोमस्य यमस्य वरुणस्य च। औष्ण्यम् तथा विक्रमम् च सौम्यम् दण्डम् प्रसन्नता धारयन्ति महात्मानो राजानः क्षणदाचरा। तस्मात् सर्वा स्ववस्थासु मान्याः पूज्याश्च नित्यदा। त्वम् तु धर्ममविज्ञाय केवलम् मोहमाश्रितः अभ्यागतम् तु दौरात्म्यात् परुषम् वदसीदृशम्। गुणदोषौ न पृच्छामि क्षेमम् चात्मनि राक्षसा मयोक्तमपि चैतावत् त्वाम् प्रत्यमितविक्रमा। अस्मिंस्तु स भवान् कृत्ये साहाय्यम् कर्तुमर्हसि शृणु तत्कर्म साहाय्ये यत्कार्यम् वचनान्मम। सौवर्णस्त्वम् मृगो भूत्वा चित्रो रजतबिन्दुभिः आश्रमे तस्य रामस्य सीतायाः प्रमुखे चरा। प्रलोभयित्वा वैदेहीम् यथेष्टम् गन्तुमर्हसि त्वाम् हि मायामयम् दृष्ट्वा काञ्चनम् जातविस्मया। आनयैनमिति क्षिप्रम् रामम् वक्ष्यति मैथिली अपक्रान्ते च काकुत्स्थे दूरम् गत्वाप्युदाहरा। हासीते लक्ष्मणेत्येवम् रामवाक्यानुरूपकम् तच्छ्रुत्वा रामपदवीम् सीतया च प्रचोदितः। अनुगच्छति सम्भ्रान्तम् सौमित्रिरपि सौहृदात् अपक्रान्ते च काकुत्स्थे लक्ष्मणे च यथा सुखम्। आहरिष्यामि वैदेहीम् सहस्राक्षः शचीमिव एवम् कृत्वा त्विदम् कार्यम् यथेष्टम् गच्छ राक्षस। राज्यस्यार्धम् प्रदास्यामि मारीच तव सुव्रता गच्छ सौम्य शिवम् मार्गम् कार्यस्यास्य विवृद्धये। अहम् त्वानुगमिष्यामि सरथो दण्डकावनम् प्राप्य सीतामयुद्धेन वञ्चयित्वा तु राघवम्। लङ्काम् प्रतिगमिष्यामि कृतकार्यः सह त्वया नो चेत् करोषि मारीच हन्मि त्वामहमद्य वै। एतत्कार्यमवश्यम् मे बलादपि करिष्यसि राज्ञो विप्रतिकूलस्थो न जातु सुखमेधते। आसाद्यतम् जीवितसंशयस्ते मृत्युर्ध्रुवो ह्यद्य मया विरुध्यतः। एतद्यथावत् परिगण्य बुद्ध्या यदत्र पथ्यम् कुरु तत्तथा त्वम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 40 सर्गः।